अथ द्वितीयस्कन्धे द्वितीयोऽध्यायः। श्रीशुक उवाच एवं पुरा धारणयात्मयोनिः नष्टां स्मृतिं प्रत्यवरुध्य दुष्टात् तदा ससर्जेदममोघदृष्टिः यदाप्ययात् प्राक् व्यवसायबुद्धिः। शाब्दस्य हि ब्रह्मण एष बन्धाः यन्नामभिर्ध्यायति तीरपार्थैः परिभ्रमंस्तत्र न विन्ददेर्तान् मायामये वासनया शयानः। अतः कविर्नामसु यावदर्थः स्यादप्रमत्तो व्यवसायबुद्धिः सिद्धेन्यधोर्ते न यथेत तत्र परिश्रमं तत्र समीक्षमानः। सत्यांशितौ किं कशिपोः प्रयासैः बाहो स्वसिद्धेः उपबर्हनैः किं सत्यञ्जलौ किं पुरुधान्नपात्या दिग्वल्कलाधौ सदि किं दुगूलैः चेरानि किं पदि न सन्ति दिशन्ति भिक्षां नैवाङ्घ्रिपाः परभृतसरिदोऽप्यसुष्यन् रुद्धा गुहा किम् अजितोऽवधि नोपसन्नान् कस्मात् भजन्ति कवयो धनदुर्मदान्तान्। एवं स्वचित्ते स्वदयेव सिद्धे आत्मा प्रियोऽर्थो भगवानन्तः तं निर्वृतो नियतार्थो भजेत संसारहेतुरुपरमश्च यत्र कस्तां त्वनादृत्य परानुचिन्तां ऋते पशूनः सतीं नाम युज्यात् पश्यन् जनं पदिदं वैधरण्यां स्वकर्मजान् परितापजुषाणां केचित् स्वदेहान्तर्हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जरधाङ्गशङ्ग गदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायदेक्षणं कदम्बकिञ्जल्कपिशङ्घवाससं लसन्महारत्नहिरण्मयाङ्गदं स्फुरन्महारत्नकिरीटकुण्टलम् ओन्नित्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्नगन्धरम् अम्लानलक्ष्म्या वनमालयाचितं विभूषितं मेखलयाङ्गुलीयकैः महातनैर्नूपुरकङ्कणादिभिः स्निग्धामलाकुञ्चितनीलकुन्थलैः विरोचमानाननहासपेशलम् अतीन लीलाहसितेक्षणोल्लसत् भ्रूभङ्गसंसूचितभूर्यनुग्रहम् ईक्षेदचिन्तामयमेनमीश्वरं यावन्मनोधारणयावतिष्ठते एकैकशोङ्घानि धियानुभावयेत् पादादि यावत् हसितं गदाभृद जिदं जिदं स्थानमपोह्य धारयेत् परं परं शुध्यति धीर्यता यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे दृष्टरिभक्तियोगः तावत् स्तवीयपुरुषस्य रूपं क्रियावसाने प्रयद स्मरेत्। स्थिरं सुखं चासनमाश्रितो यतिः यथा जिहासुरिमिमं मङ्गलोकं काले च देशे च मनो न सज्जयेत् प्राणानि यच्चेन्मनसा जिदासुः मनस्वबुद्ध्या मलया नियम्य क्षेत्रज्ञ एतां निनयेत्त्वमात्मनि आत्मानमात्मन्यवरुध्य धीरः लब्धोपशान्तिर्विरमेदकृत्यात् न यत्र कालो अनिमिषां परप्रभुः कुतो नु देवा जगतां ययिशिरे न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानं परं पदं वैष्णवमामनन्ति तत् यन्नेति नेतीति अददत् उत्सृक्षवः विसृज्य धौरात्म्यम् अनन्यसौहृदः हृदो बगुह्यार्हपदं पदे पदे इत्थं मुनिस्तु परमेत्यवस्थितः विज्ञानदृग्वीर्यसुरन्धिदाशयः स्वपाशिनाभिट्यघुतं हदोनिलं स्थानेषु षट्सून्नमये जिदक्लम नाभ्यां सिदं हृत्यधिरोप्य तस्मात् उद्धानगत्यो रसितं नयेन्मुनिः।
तदो अनुसन्धाय धिया मनस्वी स्वतालुमूलं शनगैर्नयेत तस्माद् भ्रुवोरन्धरमुन्नयेत निरुक्तशब्दाय धनोऽनपेक्ष स्थित्वा मुहूर्तार्थम् अकुण्ठदृष्टिः निर्भृत्य मूर्धन् विसृजेत् परं गदः यदि प्रयास्यन् नृपः परमेष्ट्यां वैहायसानामुत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वर्याणां गतिमाहुरन्तः बहिस्त्रिलोक्याः भवनान्धरात्मनां कर्मभिस्तां कदिमाप्नुवन्ति विद्यादभो योगसमाधिभाजां वैश्वानरं यादिविहाय सा गतः सुषुम्नया ब्रह्मपतेन च शोचिषा विदूतकल्कोदहरेरुदस्तात् प्रयादिचक्रं उपशैषुमारम् तद्विश्वनाभिं त्वदिवर्त्य विष्णोः अनीयसा विरजेनात्मनैकः नमस्कृतं ब्रह्मविधामुपैति कल्पायुषो यद्विबुधा रमन्ते अतो आनन्दस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्यादिसिद्धेश्वरजोष्टदिष्ण्यं यद्वैभरात्यं तदुपारमेष्ट्यं न यत्र शोको न जरा न मृत्युः नार्दिर्न चोद्वेगरुदे कुतश्चित् यच्चित्ततोतः कृपया नितं विधां दुरन्धदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपत्य निर्भयः आत्मनोऽनलमूर्तिरत्वन्वरन् ज्योतिर्मयो वायुमुपेत्य काले वायुवात्मनाकं बृहदात्मलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपैति योगी सबोधसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यं संसाद्य गत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपैति शान्तम् आनन्दमानन्दमयोऽवसाने एतां गतिं भागवतीं गदो यः स वै पुनर्नेह विसज्जदेङ्घ एते श्रुतिनेते नृपवेदगीते त्वयाभिपृष्टे यः सनातने च ये वै पुरा ब्रह्मणाः पृष्टः आराधितो भगवान् वासुदेवः न हन्यदोन्यः शिवः पन्दा विशदः संसृताविह वासुदेवे भगवती भक्तियोगो यतो भवेत् भगवान् ब्रह्मकास्नेन त्रिरन्वीक्ष्य मनीषया तदत्यवस्यत् कूटस्थः रदिरात्मन् यदो भवेत् भगवान् सर्वभूतेषु लक्षितः स्वात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्दृष्टाः लक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवद आत्मनः सतां कथामृतं श्रवणपुटेषु संवृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरुहान्तिहम् इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे पुरुषसंसावर्णनं नाम द्वितीयोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।